अतरिचिकादयो भेत्य पितरो ब्रह्मणर्षभम् तं क्षमस्वेति शिष्फिदुस् ततः सवीरौ रामः तेषां समीपे यो देशो हृदानां रुधिराम्भसां समन्तपञ्चकमिति पुण्यं तत्परिकीर्तिताम् येन लिङ्गेन यो देशो युक्तः समुपलक्ष्यते तेनैव नाम्ना तं देशं वाच्यमाहुर्मनीषिणः अन्तरे चैव सम्प्राप्ते कलिद्वापरयोरभूत् समन्तपञ्चके युद्धं कुरु पाण्डवसेनयोः तस्मिन् परमधर्मिष्ठे देशे भूदोषवर्जिते अष्टादश समाजग्मु रक्षौ हिण्यौ युयुत्सया एवं नामाभिनिर्वृत्तं तस्य देशस्य वै द्विजाः पुण्यश्च रमणीयश्च स देशो वः प्रकीर्तितः तदेतत्कथितं सर्वं मया वो मुनिसत्तमाः यथा देशः सविख्यातस्त्रिषु लोकेषु विश्रुतः।